मित्राणि, एकं विषयं वदामि, भवन्तः अन्यथा मा चिन्तयन्तु। ये संस्कृतं वयं जानीमः किञ्चित्, अस्माकमपि विभक्तयः काः, विभक्तीनां मध्ये कारकाणां मध्ये च भेदः कः, अथवा विभक्तीनां कारकाणां च सम्बन्धः कीदृशः कथम् इत्यादि विषयेषु स्पष्टता नास्ति। विदुषां तु स्पष्टता भवत्येव, अतः एव ते विद्वांसः। अहं वदन् अस्मि, ये संस्कृताध्ययनस्य आरम्भदशायां सन्ति अथवा संस्कृतव्याकरणस्य अध्ययनस्य आरम्भस्तरे सन्ति, तेषां कृते वदन् अस्मि। भवन्तः यदि कारकाणां विषये, विभक्तीनां विषये, तेषां सम्बन्धविषये, भेदविषये एतत् सर्वं यदि ज्ञातुम् इच्छन्ति, तर्हि अवश्यम् एकं पुस्तकं पश्यन्तु। भवद्भिः सिद्धान्तकौमुदी अन्यानि पुस्तकानि दृष्टानि स्युः, तथापि भवन्तः एकवारं कारकम् इति संस्कृतभारत्या प्रकाशितं पुस्तकम् अवश्यम् एकवारं पठन्तु, अवलोकयन्तु। किमर्थमिति चेत्, भवन्तः कारकाणां विषये जानन्ति चेदपि कथं कारकाणां विषये छात्रेभ्यः बोधनीयम् इति विषये एतत् पुस्तकं बहु उपकरिष्यति। प्रसिद्धाः विद्वांसः महाबलेश्वरभट्टमहाभागाः एतत् पुस्तकं रचितवन्तः। लक्षशः पुस्तकानि विक्रीतानि सन्ति। यदि अस्माकं हस्ते एतत् पुस्तकमस्ति, कारकविषये वयं सुलभतया पाठयितुं शक्नुमः। छात्राः अपि अवगच्छन्ति, तेपि सन्तुष्टाः भवन्ति, स्पष्टतां प्राप्नुवन्ति। अतः कारकविषये, उपपदविभक्तीनां विषये, विभक्तीनां विषये स्पष्टं ज्ञानं ते प्राप्नुवन्ति। एतत्तु मम अनुभवेन वदन् अस्मि। अतः एव भवन्तः संस्कृतभारत्याः वेब्सैट् द्वारा एतत् पुस्तकं सुलभतया प्राप्तुं शक्नुवन्ति। प्रयतन्तु नाम। भरतभुवि परिलसित काव्य मनोज्ञ भाषा।